त्वये श्रियम् मनश्चाममागोदिं सत्यमधीमहि पशूनां रूपमन्नस्तमहि श्रयतां यदः गर्गमेण प्रजा भूतामहिदं भवगर्जम श्रियं मातयमे कुले मातरं पद्ममालिनीम् आपसुगन्धनिर्गाणे विक्रीतवदमे गृहे देवीं श्रियं मातयमे कुले आद्रां पुष्करणीं मुष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्मयी लक्ष्मीं जातवेदो महाभागां आद्रायत्करणीं मुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयी लक्ष्मीं जातवेदो महाभागां महाभागाजातवेदो लक्ष्मीबलबलामिनी यस्यां नामोदास्यो स्वाहा विद्येयं पुरुषाणः प्रयलो भूत्वादुयादाद्यमन्वहं सूक्तं पञ्चदशसञ्च श्रीकावंशदशकवे पद्मानने पद्मऊरो पद्माग्नि पद्मसम्भवे मे वदति पद्माग्नि अनसौख्यल्लभाम्यहम् अश्वदायी योदायी धनदायी महासने धनं वेदि प्रदां देवी सर्वकामान् च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायदाक्षी विश्वप्रिये विश्वमनोनगोरे चत्वारभद्रमयि तन्निधत्स पुत्रभौतधरं जाम्यम् अस्मिश्वादिगमेरसम् आयुष्मन्तं करोतु मां धनमर्केर्धनं वायु धनं सूर्यो धनं वसो धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्तुते वैनते सोमं विवदवेत्राः सोमदयति सोमिनामह्यं ददातु सोमिने नक्रोधो नतमात्सर्यं नलोभो नाशुभामते भवन्ति कृतपुण्यानां भक्तानां श्रीसोरोत्तन्दपेत्सदा हरिजनिले नरोदहते तमलधरा समाहार्य शोभे भगवती